जय श्रीमन्नारायण। उत्तर अमेरिकायाम् अर्कन्सा नगरे बेण्टन्विल् क्षेत्रे स्थित श्रीरामानुजदास श्रीमन् वेणुगोपालमहोदयः भगवद्गीतायाः भाष्यं दत्तवान्। इदानीं तस्य भाष्यं संस्कृतभाषायां शृण्वन्तु। चतुर्थोऽध्यायः ज्ञानयोगः। 28तमः श्लोकः। द्रव्ययज्ञाः तपोयज्ञाः योगयज्ञाः तथा परे स्वाध्याय ज्ञानयज्ञाश्च यतयः संसितव्रताः। ओम। गीताचार्यः श्रीकृष्ण परमात्मा अर्जुन समेतम् अस्मान् सर्वान् ज्ञानयोगं शिक्षयति। परमात्मा वदति, अर्जुन, मम जन्मनः कर्मणः च विषये ज्ञानं यद्भवति तदेव अवताररहस्यज्ञानम् इति मया पूर्वोक्तं किल। तत् प्रथमज्ञानं भवति। आत्मा शरीरात् भिन्नः अस्ति इति द्वितीयज्ञानम्। अस्मिन् जगति प्रत्येकस्मिन् आत्मनि परमात्मा अन्तर्यामीरूपेण वसति, अर्थात् सर्वं ब्रह्मात्मकम् इति ज्ञानं तृतीयम्। एवं त्रिविधज्ञानेन जनाः परमात्मनः पूजाम् आराधनां च कुर्वन्ति। कर्मबद्धो कदापि न भवितव्यः इति निश्चित्य जनाः स्वकर्माणि यज्ञरूपेषु परिवर्तन्ते। इदानीम् अहं त्वां विविधान् यज्ञविधान् व्याख्यास्यामि। श्रद्धया सावधानतया शृणु अर्जुन। द्रव्ययज्ञानि, यत्र जनाः धार्मिकरीत्या अर्जितं धनं पूजार्थं देवता आराधनार्थं व्ययन्ते, तथा येषां धनस्य आवश्यकं भवति तेभ्यः सत्पात्रेभ्यः दानरूपेण ददति। एतत् द्रव्ययज्ञम् इति ज्ञायते। अनन्तरं तपोयज्ञं। तपस् इत्युक्ते अस्माकं मनसि सदा सद्विचाराः एव भवितव्याः इति निश्चित्य अनुसरणं करणीयम्। लौकिकभोगेषु स्थिताम् इच्छां न्यूनं कुर्मः चेत् तदपि तपः इति ज्ञायते। एकादश्याम् अहोरात्रौ तथा अन्य उत्सवेषु उपवास अनुसरणम् अपि तपः उच्यते। एवं मनसि सद्विचाराः, भोगस्य न्यूनता च तपोयज्ञं भवति। केचन जनाः तपोयज्ञम् अपि कुर्वन्ति। योगयज्ञं। योगम् इत्युक्ते प्राप्तुं मनसि समुद्भूता इच्छा, अर्थात् श्रीरङ्गं तथा तिरुमला इत्यादि दिव्यक्षेत्राणां दर्शनं, तत्र निवासं च, तथा गङ्गा कावेरी इत्यादि पुण्यतीर्थेषु स्नानम्, एवं विधाः इच्छाः एव योगज्ञानम् इति ज्ञायन्ते। अर्जुन, इतोपि एकं यज्ञं स्वाध्याययज्ञं। वेदाध्ययनं, वेदाभ्यासं, पुराण, इतिहास, दिव्यप्रबन्ध इत्यादि ग्रन्थानाम् अध्ययनं स्वाध्याययज्ञम् इति ज्ञायते। ततः परं ज्ञानयज्ञं। रामायणं, महाभारतं, भागवतम् इत्यादिषु ग्रन्थेषु यत् अध्ययनं कृतं तेषां गहनतरम् अर्थं प्रबुद्धेभ्यः अवगम्य पुनः प्रवचनरूपेण सर्वेषां कृते ज्ञानदानं
एव ज्ञानयज्ञम् इति ज्ञायते। अर्जुन, एवं ये कर्मयोगयुक्ताः भवन्ति ते एवं विविधयज्ञानि पूर्णश्रद्धया कुर्वन्तः अनुसरन्तः च सन्ति इति श्रीकृष्णपरमात्मा अस्मान् सर्वान् विविधयज्ञानि विवृणोति। वयमपि श्रीकृष्णपरमात्मनः उपदेशान् ध्यायन्तः अभ्यासं कर्तुं प्रयत्नं कुर्मः। द्रव्ययज्ञाः तपोयज्ञाः योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संसितव्रताः। श्रीमद्भगवद्गीतायाः सारांशः अष्टप्रतिज्ञाः च। श्रीकृष्णपरमात्मना भगवद्गीतायाः 18 अध्याये 65 श्लोकात् 70 श्लोकेषु 8 विषयाः गीतायाः सारांशरूपेण उक्ताः सन्ति। श्रीकृष्णः वदति, एतेषाम् 8 विषयाणाम् अनुसारिणः एव मम प्रियाः, अहं तान् सर्वथा रक्षिष्यामि इति। श्रीकृष्णपरमात्मनः सम्पूर्णां भगवद्गीतां श्रुत्वा अर्जुनः वदति यत् करिष्ये वचनं तव इत्युक्ते, हे कृष्ण, भवान् यथा वदति तथैव करिष्यामि। अत एव श्रीकृष्णः सर्वविधसाफल्येन जयेन च अर्जुनम् अनुगृहीतवान् अस्ति। वयमपि एतान् 8 विषयान् अनुसरेम इति प्रतिज्ञां कुर्मः। अस्य वचनस्य अपेक्षया अन्यपूजा तपः यज्ञः किमपि नास्ति एव। एताः 8 प्रतिज्ञाः स्वमनसि हृदये च धारयन्तु। एतया प्रतिज्ञया श्रीकृष्णस्य प्रीतं मुखं वयं पश्येम। इदानीम् अस्माकम् 8 प्रतिज्ञाः। भो श्रीमन्नारायण, यथा सूचितं भवता अहं सदा भवन्तं ध्यायामि। भो श्रीमन्नारायण, यथा उपदिष्टं भवता अहं सदा भक्तो भवामि। भो श्रीमन्नारायण, भवान् यावत् तृप्तिः भवेत् तावत् भवन्तं सेविष्ये। भो श्रीमन्नारायण, मम महती विश्वासः यत् अहं भवतः भक्तोऽस्मि। बद्धाञ्जलि भूत्वा भवन्तं सदा वन्दे। भो श्रीमन्नारायण, अहं भवतः वचनानि स्मरामि। मामेकं शरणं व्रज। भो श्रीमन्नारायण, भवतः चरणे एव आगतोऽस्मि। भो श्रीमन्नारायण, पुनः स्मरामि भवतः वचनं, मा शुच। अहं कदापि न दुःखो भवामि। भो श्रीमन्नारायण, श्रीमद्भगवद्गीताम् अस्मभ्यं दत्त्वा अस्मान् सर्वान् अनुगृहीतवान् अस्ति। प्रतिदिनं भगवद्गीतायाः एकं श्लोकं वा शृणोमि उत वदामि इति प्रतिज्ञां करिष्ये। भो श्रीमन्नारायण, सर्वेभ्यः मानवेभ्यः भगवद्गीता भवता अनुगृहीता अस्ति। अज्ञातेभ्यः जनेभ्यः अपि एतां भगवद्गीतां नेतुं यतिष्ये। भो श्रीमन्नारायण, यथा भवता उक्तं तथा करिष्ये। यथा भवतः इच्छा तथैव आचरणं करिष्ये। भवतः एव सेवां करिष्ये। यदि एवं श्रीमन्नारायणस्य वचनं पालयेम तर्हि तदेव प्रत्येकस्य पूजा भविष्यति। पूर्णविश्वासेन पुनः प्रतिज्ञां कुर्मः। भो श्रीमन्नारायण, करिष्ये वचनं तव। द्रव्ययज्ञाः तपोयज्ञाः योगयज्ञाः तथा परे स्वाध्याय ज्ञानयज्ञाश्च यतयः संसितव्रताः।
ॐ द्रव्ययज्ञाः तपोयज्ञाः योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संसितव्रताः। श्रीमन्नारायण करिष्ये वचनं तव। सर्वं श्रीकृष्णार्पणमस्तु। जय श्रीमन्नारायण। जय श्रीमन्नारायण। सर्वेभ्यः भक्तेभ्यः एका प्रार्थना। अस्माकं जीवने वयं सदा सपदि प्रतिफलम् इच्छेम। तदर्थम् एकं निमेषं वा दत्वा वयं नारायण अस्त्रं पठेम। नारायणास्त्रं प्राप्तुम् अन्तर्जाले www.narayanaastram.org गत्वा तत्र पञ्चिकायां स्वनाम एवं ईमेल् सङ्केतं यच्छति चेत् तत्र नारायणास्त्रं पुस्तकरूपेण अर्थात् PDF रूपेण मिलति। तस्मिन् एकः रामायणश्लोकः, गीताश्लोकः एवं विष्णोर्नाम च सन्ति। एतत् त्रयमपि मिलित्वा नारायणास्त्रं कथ्यते। प्रत्येकः श्लोकत्रयाणां विविधसंयोगं प्राप्नोति। यदा प्रत्येकः नारायणास्त्रश्लोकं 24,000 सह पठति अथवा शृणोति तदा सम्पूर्णं रामायणपारायणस्य एकमण्डलं, श्रीमद्भगवद्गीतापारायणस्य 33 मण्डलं, श्रीविष्णुसहस्रनामस्तोत्रस्य 24 मण्डलं च समापनं भवेत्। प्रतिदिनं यदि एवं क्रियते तर्हि अद्भुत एवं विशेषपरिणामः भवति। अतः भवन्तः एवं भवतः कुटुम्बजनाः अपि सपदि नारायणास्त्रं प्राप्नुवन्तु इति प्रार्थये। जय श्रीमन्नारायण।